मङ्गलम् भगवान् विष्णो मङ्गलम् गरुडध्वज मङ्गलम् पुण्डरीकाक्ष मङ्गलायतनो हरि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ओमिदग्गुं हविः प्रजाननं मे अस्तु दशवीरग्गुं सर्वगणग्गो स्वस्ताय आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्नेः प्रजां बाहुलं मे करोत्वन्नं पयोरेतो अस्मासु धत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ मङ्गलं भगवान् विष्णो मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलायतनो हरि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। आचम्याम् ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः हस्तौ प्रक्षालनं गोविन्दाय नमो नमः। ॐ यपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स वा याभ्यन्तरः सुधि। ॐ पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिजतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतो। श्रीमन्महागणाधिपतये नमः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये। ओमिदग्गुं हविः प्रजाननं मे अस्तु दशवीरग्गुं सर्वगणग्गो स्वस्ताय आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्नेः प्रजां बाहुलं मे करोत्वन्नं पयोरेतो अस्मासु धत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपिकाम् आरारदिग्यमहं गुरु मे वस्य मे वरदा भव। कर्पूरनिराञ्जनं समर्पयामि जलेन शीतलीकरणं पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनम् आरारतिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः। ॐ यज्ञेन यज्ञमयं ददेवास्तानि धर्माणि प्रथमान्यासन्न तेहनागं महिमाणः सजन्त यत्र पूर्वे साभ्याः सन्ति देवाः गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। गंगा गंगेति यो ब्रूयात् योजनानां सदैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। नाना सुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरी। मन्त्रपुष्पाञ्जलिं समर्पयामि मातेश्वरि गङ्गादिव्यै नमः। ॐ जे तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिनः
तेघाग्मुसहस्रयो जने वधन्वा नितन्मसि नमः सर्वितार्थाय जगदाधारहितवे साष्टाङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेवा शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरे हस्ते जलं गृहीत्वा अनेन कृतार्जनेन पूजनेन मादेश्वरि गंगा देवी पूजन प्रियतां नमः सत्याः सन्तु यजमानस्य कामाः बोलिए गंगा माता की जय नमः पार्वती पदये हर हर महादेव।